श्रीमत्पयोनिधिनिकेतनचक्रपाणे भोगीन्द्रभोगिमणिरञ्जितपुण्यकीर्ते योगीश शाश्वतशरण्यभवाब्धिपोत लक्ष्मीन्द्रसिंह मम देहि करावलम्बम्। ओम नमः सच्चिदानंदरूपाय परमात्मने ज्योतिर्मय स्वरूपाय विश्वमांगल्यमूर्तये प्रकृति पंचभूतानि ग्रहालोका स्वरास्तथा दिशकालाश्च सर्वेषां सदा कुर्वन्तु मंगलम्। रत्नाकरा धौतिपदां हिमालय किरीटिनीं ब्रह्मराजर्षिरत्नाढ्यां वन्दे भारतमातरम्। महेन्द्रो मलयः सख्यो देवतात्मा हिमालयः ध्येयो रैवतको विन्ध्यो गिरिश्चारावलिस्तथा गंगा सरस्वती सिन्धुर्ब्रह्मपुत्राश्च गण्डकी कावेरी यमुना रेवा कृष्णा गोदा महानदी अयोध्या मधुरा माया काशी कांची अवंतिका वैशाली द्वारका ध्येया पुरी तक्षशिला गया प्रयाग पाटलीपुत्रं विजयानगरं महत् इंद्रप्रस्थं सोमनाथः तथामृतसरप्रियं चतुर्वेदाः पुराणानि सर्वोपनिषदस्तथा रामायणं भारतं च गीता सद्दर्शनानि च जैनागमास्त्रिपिटिका गुरुग्रन्थः सतां गिरः एषा ज्ञाननिधिश्रेष्ठः श्रद्धयो कृति सर्वदा अरुन्धत्यनुसूया च सावित्री जानकी सती द्रौपदी कण्वगी गार्गी मीरा दुर्गावती तथा लक्ष्मीरहल्या चन्नम्मा रुद्रमाम्बा सुविक्रमा निवेदिता शारदा च प्रणम्या मातृदेवता श्रीरामो भरतकृष्णो भीष्मो धर्मस्तथार्जुनः मार्काण्डेयो हरिश्चन्द्रः प्रह्लादो नारदो ध्रुवः हनुमान् जनको व्यासो वसिष्ठश्च शुको बलिः दधीचि विश्वकर्माणौ पृथुवाल्मीकिभार्गवाः भगीरथश्चैकलव्यो धनुर्धन्वन्तरिस्तथा शिबिश्चरन्ति देवश्च पुराणोद्गीतकीर्तयः बुद्धाजितेन्द्रा गोरक्षः पाणिनिश्च पतञ्जलिः शङ्करो मध्वनिम्बार्कौ श्रीरामानुजवल्लभौ झालेलालोथ चैतन्यः तिरुवल्लूरवस्तथा नायन्मारालवाराश्च कम्बश्च बसवेश्वरः देवलो रविदासश्च कबीरो गुरुनानकः नरसिंस्तुलसीदासो दशमेशो दृढव्रतः श्रीमत्शङ्करदेवश्च बन्धुसायणमाधवौ ज्ञानेश्वरस्तुकारामो रामदासः पुरन्दरः बिरसा सहजानन्दो रमानन्दस्तथा महान् वितरन्तु सदैवैते दैवीं सद्गुणसम्पदम् भरतर्षि कालिदासः श्रीभोजो जकणस्तथा सूरदासश्चागराजो रसकानश्च सत्कविः रविवर्मा भातखण्डे भाग्यचन्द्रं च भूपतिः कलावंशाश्च विख्याता स्मरणीया निरन्तरम् आगस्त्यश्चं कम्बुकौण्डिन्यौ राजेन्द्रश्चोलवंशजः अशोकपुष्यमित्रश्च खारावेलः सुनीतिमान् चाणक्यचन्द्रगुप्तौ च विक्रमः शालिवाहनः समुद्रगुप्तः श्रीहर्षः शैलेन्द्रो बप्परावलः लाचिद्भास्करवर्मा च यशोधर्मा च हुणजित् श्रीकृष्णदेवराजश्च ललितादित्य उद्बलः मुसूनुरीमाननायकौ तौ प्रतापशिवभूपतिः रणजित्सिंह इत्येते मीरा विख्यातविक्रमाः मुसूनुरीनायकौ तौ प्रतापशिवभूपतिः रणजित्सिंह इत्येते मीरा विख्यातविक्रमाः वैज्ञानिकाश्च कपिलः कणदः सुश्रुतस्तथा चरको भास्कराचार्यो वराहमिहिरः सुधीः नागार्जुनो भरद्वाज आर्यभट्टो वसुर्बुधः
द्वेयो वेङ्कटरामश्च विज्ञारामानुजादयल यः रामकृष्णो दयानन्दो रवीन्द्रो राममोहनः रामतीर्थो रवीन्द्रश्च विवेकानन्द उद्यशाः दादाबाई गोपबन्धुः तिलको गान्धिराधृताः रमणो मालवीयश्च श्रीसुब्रह्मण्यभारती सुभाषप्रणवानन्दास् क्रान्तिवीरो विनायकः टक्करो भीमरावश्च पुलेनारायणो गुरुः टक्करो भीमरावश्च पुलेनारायणो गुरुः सङ्घशक्तिप्रणेतारौ केशवो माधवस्तथा स्मरणीयाः सदैवैते नवचैतन्यदायकाः अनुक्ता ये भक्ता प्रभुचरणसम्यक् संसक्तहृदयाः अविज्ञाता वीरा अधिसमर मुध्वैस्तरिपवः समाजोद्धार्तारः सुहितकरविज्ञाननिपुणाः नमस्तेभ्यो भूयात् सकलसुजनेभ्यः प्रतिदिनम् इदमेकात्मता स्तोत्रं श्रद्धया यः सदा पठेत् सराष्ट्रधर्मनिष्ठावान् अखण्डं भारतं स्मरेत्। भारत माता की जय। ओम।